पुरुषो वा अदण्ड्ये अदण्ड्ये दण्डं दण्डं प्रणयति प्रणयति ब्राह्मणेव शरीरदण्डं शरीरदण्डं स पापीयान् नरके अमुत्र सूकरमुखे निपतति तत्रातिबलैः विनिष्पिष्यमाण अवयवः यथैवेह इक्षुखण्डः आर्तस्वरेण स्वनयन् क्वचित् मूर्छितः कश्मलमुपगतः यथैवेह अदृष्टदोषाः उपरुद्धाः यस्त्विह वै भूतानां ईश्वरोपकल्पितवृत्तीनां अविविक्त परव्यथानां स्वयं पुरुषोपकल्पित वृत्तिः विविक्त परव्यथः यथामाचरति सः परत्र अंधकूपे तदभिद्रोहेण निपतति तत्र हासौ तैर्जन्तुभिः पशुमृग सरीसृपैः पशुमृग पक्षि सरीसृपैः मशक यूका मत्कुण मक्षिकादिभिः एके च अभिद्रुग्धाः तैः सर्वतः अभिद्रुह्यमाणः तमसि विहत निद्रा निर्वृत्तिः अलब्धावस्थानः परिक्रामति यथा कुशरीरे जीवः यस्त्विह वा असंविभज्य अश्नाति यत्किञ्चनोपनतम् अनिर्मित पंचयज्ञः वायस संस्तुतः स परत्र कृमिभोजने नरकाधमे निपतति तत्र शतसहस्रयोजने कृमिकुण्डे कृमिभूतः स्वयं कृमिभिरेव भक्ष्यमाणः कृमिभोजनः यावत् तदप्रताप्रहूतादः अनिर्वेशम् आत्मानं यातयते इति श्रीमद्भागवते पारमहंस्यां संहितायां पंचमस्कन्धे षड्विंशाध्याये గద్యభాగः పారాయణ కార్యక్రమాన్ని భక్తి శ్రద్ధలతో పరిపూర్ణం చేసుకున్నాం.